येनाक्षरसमां नादमधिगम्य महेशात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ माहेश्वराणि सूत्राणि अजूण ऋलुक एवं अयौज अजबरट लण यमगणनं जभञ् घढधश जबगडदश फ फ छ ठ थ च टतब कपज शशसर फल इति माहेश्वराणि सूत्राणि. So, since we have completed all the teachings, we will directly go to the chanting practice. So today and tomorrow we will, today, next class, we'll be practicing 8.4. Last two classes, we will practice all the padas of 7 and 8. अस्तु, एते अष्टमाध्यायस्य चतुर्थपादं वक्तुमिच्छन्ति कृपया हस्तमुन्नयन्तु. Those who would like to chant, kindly raise your hand. सम्यक् श्रूयते किल? श्रूयते, दृश्यते? सम्यक् श्रूयते दृश्यते च। उत्तमम्. Okay. So first we will start today with the memorizers. Those are memorized. Arun Kumar Mahodaya. राम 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 महोदय श्रूयते वा? श्रूयते. You have memorized 8-4, right? आं महोदय, आम् आम्. You can start. अथ पाणिनीयसूत्रपाठे अष्टमाध्याये चतुर्थः पादः रसाभ्यां नो न समानपदे अट्कुप्वाङ्नं व्यवायेऽपि पूर्वपदसंज्ञायामगः वनं पुरगा मिश्रकाश सिद्धकाशारिका कोटराग्रेभ्यः प्रणिरन्तक्षरेक्षु प्लक्षाम्रकार्ष्य खतिरपीयूक्षाभ्यो संज्ञायामपि विभाषौषधि वनस्पतिभ्यः अह्नो दन्तात् वाहनमाहितात् निर्गदनदपद घुमास्यति हन्ति याति वाति द्राति साति वपति वहति निर्गदनदपद घुमास्यति हन्ति याति वाति द्राति साति वपति वहति शाम्यति चिनोति देग्धिषु च उपसर्गात् बहुलम्. आम्. निर्गदनदपद शेषे विभाषा कखादवाशान्त उपदेशे अनितेः शेषे विभाषा कखाधावशान्त उपदेशे. There is no Mahaprana in Sheshe Vibhasha Kakha Da Da. No Mahaprana there. कखादावशान्त उपदेशे. Next Da. ओके ओके. कखादावशान्त उपदेशे अनितेः अन्तः उभौ साभ्यासस्य हन्तेरपूर्वस्य वमोर्वा अन्तरदेशे अयनञ्च छन्दसृद्वग्रहात् नश्च धातुस्थोरुषुभ्यः उपसर्गात् बहुलं कृत्य च निर्विभाषा हलश्च यजुपधात् टोरणाम्. आम्. नापदान्तात् टोरणां तोषी शात् झरो झरि सवर्णे उपदात् अनुदातस्य स्वरितः तोषि अनन्तरं तोषि शात् झरो झरि सवर्णे
तोषि शात् हलो यमा यमि लोपः हलो यम शात् तोषि शात् यरो तोषि शात् यरोनुनासिके यरोनुनासिकेनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलाञ्झषि अभ्यासे पूर्वस्य तु वा I don't know महोदय स्तम्भोः पूर्वस्य उदस्थास्तम्भोः पूर्वस्य उदस्थास्तम्भोः पूर्वस्य झयोः षष्ठोटी हलोयमायमि लोपः झरो झरिसवर्णे उदात्तात् अनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् रसाभ्याम् उभौ शृणाष्टुरदस्थाष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये चतुर्थः पादः। उत्तमं सम्यक् उक्तम् आं महोदय धन्यवादः। श्रीविद्या नमस्कारः। नमस्कारः प्रारम्भं कर्तुं शक्यते वा? प्रारभ्यताम् रसाभ्यान्नोणः समानपदे अट्कुप्वाङ्नुं यवायेऽपि देशे शेषे विभाषा कखादावशान्त उपदेशे देशे आनन्देशे वा भावकरणयोः प्रातिपदिकान्तनुं विभक्तिषु च एकाजुत्तरपदेणः लोट् आनिलोट् नेर्गदनदपदपदघुमास्कपिहन्ति यातिवातित्रातिप्साति वपति शाम्यति चिनो वपति वहति शाम्यति चिनोति देक्तिषु च शेषे नेर्गद नेर्गदनदपदपदघुमास्कपिहन्ति याति वाति द्रातिप्साति वपति वहति शाम्यति चिनोति देक्तिषु च शेषे विभाषा कखादावशान्त उपदेशे अनितेः अन्तः उभौ बाहुलम् उपसर्गात् बहुलं कृत्य चः नेर्विभाषा हलश्चेजुपधात् इजादेस्तनुमः चुः तोश्चुनाश्चुः ष्टुनाष्टुः नपदान्ताट्टोरनां तोषि शात् यरोनुनासिकेनुनासिको वा अचोरहाभ्यां द्वे अनचि च अभ्यासे चर्च हरि च वावसाने अणोप्रगृह्यस्यानुनासिकः अनुस्वारस्य Wait a second. Next, whatever sutras I tell that sutra and tell the previous sutra. That is, go backwards. Okay. Okay. षष्ठोटी झयोहोऽन्यतरस्याम् उदस्थास्तम्भोः पूर्वस्य 60 which is the 60th. I'm thinking तोर्लि वापदान्तस्य अनुस्वारस्य यैपदसवर्णः अणोप्रगृह्यस्यानुनासिकः गालवानां नोदात्त
तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् उदात्तादनुदात्तस्य स्वरितः छरोझरि सवर्णे पदान्तस्य पदान्तस्य Okay, न what is the next? शेषान्तस्य Tell. Okay, tell the sutra after padantas. पदान्तस्य पदव्यवायेऽपि क्षुब्नादिषु च तोष्टुनाष्टुः न Padasya. Is there a sutra padasya? I think no, it's in only 8-1, I think so. Okay, so tell the sutra after that. Padasya. पदस्य पदात् अनुदात्तं सर्वमपादादौ आमन्त्रितस्य च युष्मदस्मदोष्टः Upadhaya. वोरुपधाया दीर्घैकः हलि च Which pada? 8.2 I am getting it only. Okay, any other pada? Any Upadhaya hrasvaha. Is there a sutra? Upadhaya hrasvaha. I have not yet heard of it. Okay, but there is another upadhaya 7-2. In which pada? 7-2. 7th adhyaya, second pada. Okay, anyhow, practice and come. Well recited. 8-4 you have memorized properly, but previous padas also you need to constantly revise. Okay. Okay. Bahulan Chandasi, do you remember? Yes. Tell Bahulam Chandasi, where all you have encountered till now. I had got 97 in 97? 7.3. Okay. 7.4, What comes after that? 78. 7.3. After that, what is the next sutra? 397. After that, can you tell the next one? Rudashcha panchabhyah. Okay. What? Which other Bahulan Chandasi can you remember? 7.4, 78. Okay. Next. 7.1, 8 sutra, 10 and 103rd. Okay. What comes after 10th? Neda matasorakoho. What comes after 8? 719. Which is the sutra? Atobhisa ais. Okay. Bahulan chandasi. Okay. Okay. In the second adhyaya, In the second adhyaya, I can't find any Bahulan chandasis there. there are 3 Bahulan, 3 or at least 2 are there. Bahulan Chandasi. Second adhyaya. Dvitiya adhyaya. 7.2. जी अध्याय और 2.4. पादा Oh, 2.4. 2 she has Adhyaya, not adhyaya. yet learnt. 1 and 2 she did not attend. Only 7th onwards she started. Oh, is it? Okay, okay. Oh, okay. Then okay. Okay. Then you have told all the sutras. Okay. But Shridhi, you need to learn 1 and 2 also. When will you learn? I'll start learning. Start learning when? She is saying she would like to learn it before the third one starts. Very good.
Okay. ಧನ್ಯವಾದ ಶ್ರೀವಿದ್ಯೆ. Anyone else who has memorized? Huh? ಧನ್ಯವಾದ. I think Muttulakshmi Bhagini is not here. She will not be available, I guess. Anyone else? Sandala Padmavati Bhagini, have you memorized? कृतवती पश्यामि प्रयत्नं करोमि महोदय अस्तु किञ्चित् अतः वदतु पाणिनि मध्ये मध्ये पृच्छामि वा? पृच्छतु, प्रयत्नं करोमि, शनैः शनैः वदामि. चिन्ता अथ पाणिनीयसूत्रपाठे अष्टमाध्याये चतुर्थः पादः. अथ रसाभ्यां नोणः समानपदे अट्कुप्वाङ्नुं व्यवायेपि पूर्वपदात् संज्ञायामगः. अथ वनं पुरगा मिश्रका सिद्धका चारिका कोटराग्रेभ्यः प्रनिरन्त शरे कुमति च कुमति च एकनिमिषम् उपसर्गात् समासे अपि नोपदेशस्य हीनुमीनाः आनिलोट् हिनुमीना. There is no sarga. हिनुमीना नेर गद नद पत Hinumina after that. हिनुमीना अनिलोट् आनिलोट् नेर गद नद पत पद घुमास्यति हन्ति याति वाति द्राति सति वपति वहति पासत् साति स्पाति स्पाति वहति वपति वहति. When you are telling dratip sati द्रातिप् साति द्रातिप् साति वपति वहति शाम्यति चिनोति दिग्दिषु च शेषे विभाषा खद वसन्त उपदेशे वशान्त उपदेशे अनितेः अन्तः उभौ साभ्यासस्य सनुमः इजादे सनुमः सम्यक् वा? इजादे सनुमः वा निंस निक्ष निन्दा न बाभूपु कमि गमि प्ययि वेपां गमि पनि प्यायि वेपां बाभू कमि गमि प्यायि वेपां नभाभूपु कमि नभाभूपु कमि गमि प्यायि वेपां शुनाष्टुः न पदान्तटोरनाम तोषि शात् यरोनुनासिकोनुनासिकः खरिच लास्ट हरिच उदस्तास्तंभो पूर्वस्य सम्यक् वा महोदय? हरिच उदस्तास्तंभो पूर्वस्य जयोहोन्यतरस्यां षष्चोटि अणोप्रगृह्यस्यानुनासिकः षष्चोटि हलियमां यमि परे हेमि लोपः झरोझरि सवर्णे
उदात्तादनुदात्तस्य स्वरितः नोदात्त स्वरिते दयमा गार्ग्य काश्यप गालवानां रसाभ्यमुभौ उभौ रुदस्था अष्टौ सम्यक् सम्यक् उक्तं प्रयत्नं करोमि किञ्चित् सम्यक् उक्तं धन्यवादः अत्युत्तमं धन्यवादाः I think no one else has memorized, so we'll go to chanters. हेमावती शंकर भगिनी एकं प्रथमतः न अथ पाणिनीयसूत्रपाठे अष्टमाध्याये चतुर्थः पादः रसाभ्यां नोणः समानपदे अट्कुप्वाङ्नुं व्यवायेऽपि पूर्वपदात् संज्ञायामगः वनं पुरगामि श्रकासि एकनिमिषम् उपरि वनं पुरगामि श्रकाशारिकाकोटराग्रेभ्यः पुनिरन्तः सरेक्षुप्लक्षाम्रकार्ष्य खदिरपीयूक्षाभ्यो संज्ञायामपि विभाषौषधि वनस्पतिभ्यः अह्रोधन्तात् वाहनमाहितात् unhodhantat. Have problem with my eyes, cataract, so I'm not able to see properly. Okay, sorry. And it's early morning here. वाहनमाहितात् पानं देशे वा भावकरणयोः प्रातिपदिकान्तनुं विभक्तिषु च एकाजुत्तरपदेन कुमति च उपसर्गादसमासेऽपि नोपदेशस्य स्क्रोल् करोति वा महोदय हिनुमीना आनिलोट् नेर्गद नद पत पद घुमास् नेर्गद नद पत पद गुमास्यति हन्ति याति वाति द्राति प्साति वपति वहति शाम्यति चिनोति देग्धिषु च शेषे विभाषा दाव शान्त उपदेशे अनितेः अन्तः उभौ साभ्य धन्यवादः क्षम्यतां महोदय सम्यक् अजान् from 21, right? yes उभौ सभ्यासस्य साभ्यासस्य उभौ साभ्यासस्य हन्तेरत्पूर्वस्य वमूर्वा अन्तरदेशे अयनच छन्दस्युर्द वग्रहात् नश्च धातुस्तोरुषुभ्यः उपसर्गात् बहुलं कृत्यचः नोर्विभाषा हलश्च ईजुपदात् हलश्चेजुतु हलश्चेजुपधात हलश्चेजुपधात् हलश्चेजुपधात् is it okay Mauda? सम्यक् इजादिस् सनुमः वाणिं सनिक्षणीन्दं नभाभूकमिगमित् यायि वेपां षट्पदान्तत्
पदान्त निशिशान्तस्य पदान्तस्य पद व्यवायेति शुभ्नादिषु च स्नोश्चूनाश्चुः धन्यवादाः महोदय, धन्यवादाः, सम्यक् उक्तम्। नेक्स्ट् शारदा भगिनी। महोदय, ष्टुनाष्टुः न पदान्ताट्टोरणां तोषि शात् येरोनुनासिकेनु नासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि स्क्रोल् करोतु उपरि शरोचि प्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलां झषि अभ्यासे चर्च खरि च वावसाने अणो प्रगृह्य स्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वा पदान्तस्य तोर्लि उदस्तातम्भोः पूर्वस्य झयोः न धन्यवादाः। धन्यवादः महोदय। नेक्स्ट् भाग्यलक्ष्मी भगिनी। नमस्ते। नमस्कारः। झयोहोऽन्यतरस्यां शश्चोटी हलो यमायमिलोपः झरो झरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्यस्य मगार्ग्यकाश्यपगालवानाम् आ रसाभ्यामुभौष्टुनाष्टुरुदस्थाष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्यायस्य चतुर्थः पादः। अध्यायश्च Maybe you can start from 1 to 20 also. That was very less. रसाभ्यां नोणः समा अथ पाणिनीयसूत्रपाठे अष्टमाध्यायस्य चतुर्थः पादः। रसाभ्यां नोणः समानपदे अट्कुप्वाङ्नुं व्यवायेऽपि पूर्वपदात् संज्ञायामगः वनं पुरगामिश्रका सिद्ध्रका शारिका कोटराग्रेभ्यः प्रणिरन्तशरेक्षुप्लक्ष्याम्रकाश्य खदिरपीयूक्षाभ्यो संज्ञायामपि विभाषौषधि वनस्पतिभ्यः अन्नोदन्तात् वाहनमाहितात् पानन्देशे वा भावकरणयोः प्रातिपदिकान्तनुं विभक्तिषु च एकाजुत्तरपदेणः कुमति च उपसर्गादिसमासेऽपि हिनुमीना आनिलोट् नेर्गदनदपतपदघुमास्यति हन्ति याति वातिद्रातिप्साति वपति वहति शाम्यति चिनोति देग्धिषु च शेषे विभाषा कखादावशान्त उपदेशे अनितेः अन्तः उभौ साभ्यासस्य अलम् धन्यवादाः। नेक्स्ट आने भगिनी। नमस्ते। उभौ साभ्यासस्य उभौ साभ्यासस्य अन्तेरत्पूर्वस्य वमोर्वा अन्तरदेशे अयञ्च छन्दसिर्धवग्रहात् नश्च धातुस्थोरुषुभ्यः
उपसर्गाद् बहुलं कृत्स्य च निर्विभाषा हलश्च इजुपदात् इजादेः सनुमः वा निंसनिक्षनिन्दाम् नभाभूभूकमिगमिप्यायिवेपाम् षात् पदान्तात् नशेषान्तस्य पदव्यवायेऽपि क्षुभ्यादिषु च क्षुभ्नादिषु च क्षुभ्नादिषु च स्थोश्चुनाश्चुः ष्टुनाष्टुः न पदान् धन्यवादः धन्यवादाः नेक्स्ट् सुब्बलक्ष्मी भगिनी नमस्कारः आचार्य नमस्कारः स्तोश्चुनाश्चुः ष्टुनाष्टुः न पदान्ताट्टोरनां तोषि शात् यरोनुनासिकेनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलां झषि अभ्यासे चर्च खरि च वावसाने अणोप्रगृह्यस्यानुनासिकः अनुस्वारस्य यै परसवर्णः वा पदान्तस्य तोर्लि उदस्थास्तम्भोः पूर्वस्य झयोः षष्ठोटि हलोयमां यमिलोपः झरोझरि सवर्णे उदात्तानुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्य काश्यपगालवानाम् अ रसाभ्यां बुभौ ष्टुनाष्टुरुदस्थाष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये चतुर्थः पादः सम्यक् उक्तम् धन्यवादः आचार्य चित्रा भगिनी नमस्कारः महोदय अथ पाणिनीयसूत्रपाठे अष्टमाध्याये चतुर्थः पादः रसाभ्यां नो नः समानपदे अट्कुप्वाङ्नुं व्यवायेऽपि पूर्वपदात् संज्ञायामगः वनं पुरका मिश्रका सिद्रका शारिका कोटराग्रेभ्यः प्रनिरन्तः शरेक्षुप्लक्षाम्रकार्ष्यखदिरपीयूक्षाभ्यो संज्ञायामपि विभाषौषधिवनस्पतिभ्यः अन्नोदन्तात् वाहनमाहितात् पानन्देशे वा भावकरणयोः प्रातिपदिकान्तनुं विभक्तिषु च एकाजु उत्तरपदेनः कुमति च उपसर्गादसमासे पिणोपदेशस्य किनुमीना आनिलोट नेर्गदनदपतपदगुमास्यति हन्ति याति वाति द्राति प्साति वपति वकति शाम्यति चिनोति देग्दिषु च शेषे विभाषा कखादावशान्त उपदेशे अनितेः अन्तः उभौ साभ्यासस्य अलं भगिनी धन्यवादाः अनुराधा भगिनी नमस्कार आचार्य नमस्कारः 24 उभौ साभ्यासस्य हन्तेरत्पूर्वस्य वमोर्वा अन्तरदेशे अयनञ्च छन्दस्यूदवग्रहात् नश्च धातुस्थोरुषुभ्यः उपसर्गात् बहुलं कृत्य च निर्विभाषा हलाश्चेजुपधात् इजादेः सनुमः वा निंसनिक्षनिन्दां
नभा भूपूकमिगमिप्यायि वेपां शात्पदान्तात् न शेषान्तस्य पदान्तस्य पदव्ययायेऽपि क्षुप्नादिषु च स्तोष्टुनाष्टुः। धन्यवादः, सम्यक् उक्तम्। धन्यवादः। अपराजिता। हाँ महोदय। ष्टुनाष्टुः न पदान्ताट्टोरणां तोषि स्यात् यरोनुनासिकेऽनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलाञ्झषि अभ्यासे चर्च हरि च वावसाने अणोप्रगृह्यस्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वापदान्तस्य तोर्लि उदस्थास्। धन्यवादः. Or maybe Aparajita finish this. 8 more are there. उदस्थास्तम्भोः पूर्वस्य झयोऽन्यतरस्यां षष्ठोटि हलो यमां यमि लोपः झरो झरि सवर्णे Yamanyami. हलो यमां यमि लोपः झरो झरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानां रसाभ्यामुभौ ष्टुनाष्टुरुदस्थाष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये चतुर्थः पादः। उत्तमम्, सम्यक् उक्तम्। धन्यवादः महोदय। धन्यवादाः। सुब्बराव महोदय। नमस्कारः महोदय। नमस्कारः। रसाभ्यां नोनः समानपदे अट्कुप्वाङ्नुं यवायेऽपि पूर्वपदात्संज्ञाया मगः वनं पुरगामि स्रकासिध्र काशारि काकोटराग्रेभ्यः प्रणिरन्त शरेक्षु कार्श्यकदिरपि यूक्षाभ्यो संज्ञायामपि विभाषौषधि वनस्पतिभ्यः अह्नोदन्तात् वाहनमाहितात् पानं देशे वा भावकरणयोः प्रातिपदिकान्तनुं विभक्तिषु च एकादुत्तरपदेर्णः कुमति च उपसर्गादसमासेऽपि नोपदेशस्य इनुमीना आनिलोट् नेर्गदनदपतप दघुमास्यति अन्ति याति वाति द्राति साति वपति वहति शाम्यति चिनोति देग्धिषु च शेषे विभाषा कखादा वशान्त उपदेशे अनितेः अन्तः उभौ साभ्यासस्य। धन्यवादः, सम्यक् उक्तम्। धन्यवादः महोदय। नमस्कारः। नमस्कारः। लङ्का सूर्य भगिनी। नमस्ते महोदय। नमस्कारः। उभौ साभ्यासस्य हन्तेरपूर्वस्य वमोर्व अन्तर्देशे अयं न च छन्दस्युरुद वग्रहात् नश्च धातुस्थोरुषुभ्यः
उपसर्गाद् बहुलं स्वल्पम् उपरि करोतु वा? उपसर्गाद् बहुलं कृत्य च निर्विभाषाः हलश्च हलश्च इजुपदात् इजादेः सनुमः निन्दां न बाभूवूपमिगमित्यायिवेपां शात् पदान्तात् न शेषान्तस्य पदान्तस्य पदव्ययवायेऽपि शुभ्नादिषु च स्तुनाष्टुः न धन्यवादाः पदान्तात्पूर्णम्। धन्यवादः। धन्यवादाः गीता किशोर भगिनी। हरि ओम् अग्रज। हरि ओम्। तुनाष्टुः न पदान्ताट्टोरणां तोहोषि शात् यरोनुनासिकेऽनुनासिको वा अचोरः आदिन्याक्रोशे पुत्रस्य शिरोचि त्रिभृतिषु शाकटायनस्य सर्वत्र शाकलस्य शरोचि त्रिप्रभृतिषु क्षम्यतां शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां छलां झषि अभ्यासे चर्च खरी च वावसाने अणो प्रगृह्यस्यानुनासिकः अनुस्वारस्य यै परः सवर्णः वा पदान्तस्य तोर्लि उदस्थास्तम्भो पूर्वस्य एकं क्षणं तत्र आदौ तत्र स्तम्भोः इत्युक्ते तकारस्य महाप्राणत्वं नास्ति। उदस्थास्तम्भोः पूर्वस्य उदस्थास्तम्भो पूर्वस्य झयोः नकरस्यां चष्ठोटि अलो यमां यमी लोपः झरो झरि स्वर्णे उदात्तानुदात्तस्य स्वरितः एकं क्षणं झरो झरि सवर्णे झरोझरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदय मगार्घ्य काश्यपगालवानां रसाभ्याम् उभौ उधस्था अष्टौ इति पाणिनीयसूत्रपाठे अष्टमाध्याये चतुर्थः पादः। धन्यवाद महोदय। धन्यवादः सम्यक् उक्तम्। Today we will end the class with this. सर्वेपि अभ्यासं कुर्वन्तु। अभ्यासं कृत्वा अग्रिमकक्षायाम् आगच्छन्तु। येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। धन्यवादाः। धन्यवादः महोदय। धन्यवादः महोदय।